आज मैं कुछ प्रयोग सिद्धि बतलाता हूँ। जैसे शुद्धि उपास्य, शुद्धि उपास्य इति स्थिते इको जनाचि इति सूत्रेण स्थानप आंतर्जादिकारस्य यकारे शुद्धय उपास्य इति जाते अनल विधाविति निषेधेन स्थानीय पदादेशो नल विधो इत्यस्य अप्राप्तावपि अचः परस्मिन् पूर्व विधो इति जकारस्य स्थानीयपदभावेन अच्त्वमाश्रित्य अनचि च इति सूत्रेण द्वित्वा प्राप्तो न पदान्त इति सूत्रेण दुर्वचने कर्तव्ये स्थानीयपदभाव निषेधेन अच परत्वाभावात् द्वितीये जाते झलांग झस झसी इति पूर्व धकारस्य दकारे शुद्धोपास्य इति सिद्धम्। अत्र संयोगान्तस्य लोपः इत्यनेन जकारस्य दर्शनाभाव रूप लोपस्तु न जन प्रतिषेधो वाच्यः इति वार्तिकेन तन्निषेधात्। लाकृति लवर्णस्य आकृतिरिव आकृतिर्जस्य सः ली आकृति इति स्थिते इको जनचित्यनेन दन्तस्थान साम्यात् लीवर्णस्य लकारे कृते लाकृति इति सिद्धम्। विष्णवे विष्णो ए इति स्थिते यथासंख्य मनुदेशः समानाम इति ज्ञापकात् एचो एवायावः इत्यनेन ओकारस्य अवादेशे इति विष्णवे। गव्युति जुधातरोधिकरणे अक्तिन प्रत्यय कृते उतिजुति इत्यादीनां निपातनात् दीर्घे युति इति गव्युति इत्यस्य गोप्रचार भूमि इत्यर्थे गोर्जुतो छन्दस्य उपसंख्यानम् इति वार्तिकेन बान्तादेशे गव्युति इति गव्यति इति क्रोश जुगम इत्यर्थ पक्षे तु लोकेपि अद्व परिमाणे च इति वार्तिकेन बान्तादेशो बोध्यः बान्तोज प्रत्यय इत्यनेनात्र बान्तादेशस्तु न जुति शब्दस्य प्रत्ययत्वाभावात्। लभ्यम लुई छेदने इति धातोर्जत प्रत्यय कृते गुणे लोजम इति स्थिते धातोस्तन्निमित्तस्व इत्यनेन ओकारस्य धात्वत्वात् जादि प्रत्यय निमित्तकत्वात् च बान्तादेशे लभ्यम इति सिद्धम्। हरे एहि इति स्थिते एचो एवायावः इत्यादेश
लोप साकल्य स्थिति जलोपे हर एहि इति भूते आद गुण इति गुणे प्राप्ते पूर्वत्र सिद्धम इत्यनेन जलोपस्या सिद्धत्वात् गुणाभावे हर एहि इति जलोपाभाव पक्षे हर जेहि इति भवति। कानि सन्ति ननु वाक्य संस्कार पक्षे कानि सन्ति को अस्तः इत्यादो अचः परस्मिन् पूर्व विधो इति सूत्रेण स्थानिबद्ध भावाद अस धातु घटकाकार रूपा अच्युत माक्षिक जड़ावादेशो कथन नेति चेन्न जड़ादि रूप पद चर्मावयव कार्ये कर्तव्ये नो पदांत इति सूत्रेण अस्थानिबद्ध भाव निषेधात् इति। कृष्णर्धि रिद्ध धातो अक्तिन झखस तथो इति गत्वे रिद्धि इति कृष्ण रिद्धि स्थिते ऋकारस्य गुण वृद्धो आरारावेव इति भाष्योक्त्या आद गुण इत्यनेन अकार ऋकारयो स्थाने गुणे अकारे तस्य उरन रप्र इत्यनेन रप्रत्वे कृष्णर्धि इति सिद्धम्। अत्र धात्वन्तस्य धकारस्य अचोराभ्यां द्वे इति द्वितीया भावे सति झरो झरी सवर्णी इति लोपे च सति एक धकारकं कृष्णर्धि इति तस्यैव धात्वन्तस्य ऋद्धेर धकारस्य द्वितीया भावे लोपे असति द्वि धकारकम अथवा तस्यैव द्वितीय लोपे च सति द्वि धकारमेव कृष्णर्धि इति तस्यैव द्वितीय सति लोपे च असति द्विधकारकं कृष्णर्धि इति तदुक्तं मूले द्वितीया भावे लोपे सत्येकधम इति दिक्। तबलकारः तबल ऋकारः इति स्थिते आद्गुण इत्यनेन अकार लिकारयो स्थाने गुणे अकारे तस्य उरन रप्र इत्यनेन लप्रत्वे तबलकारः इति सिद्धम्। अत्र जनो मयो द्वे वाच्ये इत्यस्य जनः परस्य मयो द्वितीयम् इति व्याख्याने ककारस्य द्वितीयं लकारस्य तु अनच चेत द्वितीयं तेन रूप चतुष्टयं बोध्यम तथा ही लकारस्य द्वितीये ककारस्य द्वितीया भावे च सति द्विलकारकमेककारकं च प्रथमं रूपम् ककारस्य द्वितीये लकारस्य द्वितीया भावे द्विककारमेकलकारकं च द्वितीयं रूपम् लकार ककारयोः अपि द्वितीया भावे एक लकार एक मकारकं च तृतीयं रूपम् लकार ककारयोर उभयोरपि द्वितीये द्विलकारकं द्विककारकं च चतुर्थं रूपम् इति तदुक्तं मूले द्वितीयं लस्येव कस्यैव इत्यादि। अवेहि आ इहि एहि अब एहि इति स्थिते ओमांगोस्यति परत्वे अवेहि इति जानीहि इत्यर्थः ननु जेन न प्राप्ति न्यायेन इत्येधत्युढसु इति वृद्धिर्हि यथा एङि पर रूपम इत्यस्यापवादस् तथा ओमांगोस्य इत्यस्यापि कथन्नेति चेन्न पुरस्तादपवादा अनंतरान विधीन बाधन्ते नोत्तरान इति न्याये नेयं वृद्धि एङि पर रूपम इत्यस्य बाधिका न तु
ओमांगोश्चेत्यस्येति मूले प्रतिपादिकत्वात्। अयं भावः इत्येतत्यूठसु इत्युत्तरं कानिचित् सूत्राणि पठित्वा एङि पररूपम् इति पठित्वा पुनः कतिपयानि सूत्राणि पठित्वा ओमांगोश्चेति पठितं। ततस्य उक्तान्यायेन इत्येधातोत् वृद्ध्या एङि पररूपम् इत्येव बाध्यते न तो ओमांगोश्चेति तेन अवै इति वृद्धिरसाधुरेव इति। उपेड कीयति एङि पररूपम इति सूत्रे वासुपि इत्यनुवर्त्य एङि पररूपम इति प्रथमं वाक्यम् अवर्णान्तादुपसर्गात् देङादि धातो परे पररूपमेकादेशः स्यादिति तदर्थः। उदाहरणं तु प्रेजते इत्यादि अत्र नित्यमेव पररूपं भवति। वासुपि इति तु द्वितीयं वाक्यम् अत्र एङि पररूपम् इत्यनुवर्तते धातो उपसर्गादित्यादि च। ततश्च अवर्णान्तादुपसर्गादेङादो शुभ धातो परे पररूपमेकादेशो वा स्यादित्यर्थो भवति। तेन उप एड्कीयति इति स्थिते विकल्पे नानेन पररूपे उपेड्कीयति इति पक्षे वृद्धिरेचि इति वृद्धो उपेड्कीयति इति भवति इति सिद्धम्। शकन्धु शकानां विशेषाणाम् अन्धुः कूपः शकन्धुः। शक अन्धु इति स्थिते सवर्ण दीर्घ प्राबाध्य शकन्द्वादिको पररूपं वाच्यम् इत्यनेन पररूपे उक्तं रूपं सिद्धम्। अत्र तत् पररूपं त्रिसंज्ञकस्य भवति। त्रिसंज्ञा च अचोन्त्यादि टी इत्यनेन आद्यन्तपदेकस्मिन् इति वचनात् ककारोत्तरवर्तिनः अकारस्य भवतीति न विस्मर्तव्यम्।